सर्वोपचारान् समर्पयामि नमः। ॐ ततः आदौ पांचभौतिकशरीरशुद्धिद्वारा शरीरे परशिवतेजस्सम्पादनद्वारा श्री विष्णुआदित्य गणपत्यम्बिका समेत उमामहेश्वर परिपूर्णानुग्रह प्रसाद सिद्ध्यर्थं रुद्राभिषेकं कर्तुम् अधिकार सिद्ध्यर्थं महान्यासं करिष्ये। ओम श्री गुरुभ्यो नमः। हरि ओम अथातः पंचांगरुद्राणाम् ओंकार मंत्र संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओंकाराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ओम भूर्भुवस्सुवः ओम नमस्ते रुद्रमण्यवतो हरिषभे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यातरिषु शिवतमाश्वं बभोवते धनुः शिवा शरव्यायातमतया नो रुद्रमुदया। ॐ नमो भगवते रुद्राय नमो पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ओम भूर्भुवस्सुवः ओम निधनपतये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। शर्वाय नमः। शर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय नमो दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ शिं अपैतु मृत्युरमृतं न आगमवैवस्वतो नो अभयं कृणोतु। पर्णं वनस्पतेरिवाभिनश्यीयतां रयिः सततान्नः शचीपतिः। ॐ नमो भगवते रुद्राय शिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकिः कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ प्राणानां ग्रन्थिरसि रुद्रोपाभिशान्तकः तेनान्नेनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्र स्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यो रुद्रो अग्नो यो अप्सु य ओषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु। ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ नं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवर्ताग्नितमित्रविक्तकनकप्रस्पर्ध्यते गोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुलोलपिङ्गलजटाभारप्रबद्धोरकं वन्दे सिद्धसुरासुरेन्द्रगतं पूर्वमुखं शूरिणः। ॐ नमो भगवते रुद्राय नमो पूर्वमुखाय नमः।
मम अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते रुद्ररूपेभ्यः कालाभ्रभ्रमराजरद्युतिनिभं यावत्तपिङ्गेक्षणं कर्णोद्भासितभोग्यमस्तकमणिप्रोद्येतदंष्ट्राङ्कुरं सर्पप्रोदकपालशक्तिशकलव्याप्येन सच्छेखरम् वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम् ॐ नमो भगवते रुद्राय मम ॐ दक्षिणमुखाय नमः ॐ शिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमात् भवोद्भवाय नमः प्रालेयाचलबिन्दुकुन्दधवलं भोक्षेरथेन प्रभम् भस्माभ्यक्तमनङ्गदेहदानज्वालावलीलोचनम् ब्रह्मेन्द्रादिमरुद्गणे स्तुतिपतेरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थानोर्मुखं पश्चिमम् ॐ नमो भगवते रुद्राय शिशिं ॐ पश्चिममुखाय नमः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोमनाय नमः गौरं कुङ्कुमपङ्किलं सुदरकं यापाण्डुरङ्गस्थलम् भुरविक्षेपकटाक्षवीक्षणसंसक्तकर्णोत्फलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् ॐ नमो भगवते रुद्राय वां ॐ उत्तरमुखाय नमः ॐ यं ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मा शिवो मे अस्तु सदा शिवो व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशत्त्वात्मकं तस्मादुत्तमतत्त्वमक्षरगतं ध्येयं सदा योगिभिः ओंकारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्याप्तितेजोमयम् ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वमुखाय नमः पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तथोत्तरे ऐशान्यां पातमेशर्षोऽत्याग्नेयां पार्वतीपतिः नैऋत्यां पातमेरुद्रवायव्यां निरलोहितः ऊर्ध्वे त्रिलोचनः पातु मकरायां महेश्वरः एताभ्यो दशदिभ्यस्तु पातु शङ्करः नारुद्रो रुद्रमर्चयेत् व्यासपूर्वकं जपहोमार्चनाभिषेकविधिं यास्यामः ॐ या रुद्रशिवातनोरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गतिशन्ताभिचाकशीः शिखायै नमः ॐ महत्यर्णवेन्तरिक्षे भवाधि एषां सहस्रयोजने वधन्वानितन्मसि शिरसे नमः सहस्राणि सहस्रशो ये रुद्राधिभूम्याः तेषां सहस्रयोजने वधन्वानितन्मसि ललाटाय नमः भ्रवोर्मध्ययाय नमः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् नेत्राभ्यां नमः नमः श्रुत्याय च पथ्याय च नमः पाट्याय च वीर्याय च नमः सूद्याय च नमो नाद्याय च वैशन्ताय च कर्णाभ्यां नमः मानस्तोकेतनये मान आयुष्मानो गोषुमानो अश्वेश्वरीरिषः वीरान्मानो रुद्रभामितो वधेर्हविष्वन्तो नमसा विधेमते नासिकायै नमः अवदत्यधरस्वं सहस्राक्षशते शुधे निशीर्षयानां मुखाशवोनः सुमना भव मुखाय नमः नीलग्रीवाश्रुतिकण्ठाः शतवाधाः क्षमाचराः तेषां सहस्रयोजने वधन्वानितन्मसि कण्ठाय नमः नीलग्रीवाश्रुतिकण्ठादिवको रुद्रापश्रुताः तेषां सहस्रयोजने वधन्वानितन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नागताय धृष्टये उभाभ्यां वदते नमो बाहुभ्यान्तमधन्वने बाहुभ्यां नमः याते हेतर्मे धृष्टमहस्ते बभूवते धनुः तया अस्मान् विश्वतस्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः ये तीर्थानि प्रचरन्ति सुकामन्तो निषङ्गिणः तेषां सहस्रयोजने वधन्वानितन्मसि हस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमान् भवोद्भवाय नमः अंगुष्ठाभ्यां नमः वामदेवाय नमो
ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तर्जनेभ्यां नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मा शिवो मे अस्तु सदा शिवो कनिष्ठिकाभ्यां नमः नमो मह्युरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षेपकेभ्यो नमो विचलमत्केभ्यो नमः आलहतेभ्यो नमः आलीवत्केभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः पृष्ठाय नमः नमः सक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मकारेभ्यश्च वो नमः कक्ष्याभ्यां नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः पार्श्वाभ्यां नमः विद्यन्धवः कपर्दिनोक्षल्यो बाणवागं पुता अनेशन्नस्येषव आभुरस्य संगतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीन्द्यावतेमाकस्मै देवाय हविषा विधेम नाभ्यै नमः मेघस्तम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्यं वसाद आचर पिनाकं बिभ्रदागहि कट्यै नमः ये भूतानाधिपतयो शिखासः कपर्दिनः तेषां सहस्रयोजने वधन्वानि तन्मसि गुह्याय नमः ये अन्येषु विविध्यन्ति पात्रेषु विपदो जनानो तेषां सहस्रयोजने वधन्वानि तन्मसि अन्दाभ्यां नमः सशिराजातवेदाः अक्षरं परमं पदं वेदानां शिरमुत्तमं जातवेदसे शिरसि माता ब्रह्मा भूर्भुवस्सु परो अपाय नमः मानो महान्तपदमानो अखण्डमानक्षन्तपदमान उक्षितं मानो वधेयः पितरं मोदमातरं प्रियामानस्तनवो रुद्रवीरिषः ऊरुभ्यां नमः एष ते रुद्रभागस्तन्विषः स्वदेना वसेन परो मूलवतो दीह्यतदधर्मापिनाकहस्तः कृत्यवासाः चकाभ्यां नमः सगं सृष्टजित्सो अपापाः शर्धयोर्ध्वधन्वा प्रतिहिताभिरस्ताः बृहस्पते परिदीयारथेन क्षोहामित्रागम् अपबाधमानः जङ्घाभ्यां नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वोऽह्येश्वरस्तस्मै रुद्राय नमो अस्तु गुल्फाभ्यां नमः ये पथां पथिरक्षयैलपुटाय यज्ञः तेषां सहस्रयोजने वधन्वानि तन्मसि पादाभ्यां नमः अध्यपोचनधिमत्ता प्रथमो दैव्योऽभिषतो अहीतुश्च सर्वाजम्भयन् सर्वाश्रयादुधान्यः कवचाय नमः नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीदुषे अथो ये अस्य सत्त्वानोहन्तेभ्यो करन् नमः तृतीयनेत्राय नमः प्रमुञ्चधन्वनस्तमभयोरात्रियोज्यां याश्च ते हस्तैषवः पराता भगवोमुप हस्ताय भटो य एतावन्तश्च भूयाकुंसश्च दिशो रुद्रावितस्थिरे तेषां सहस्रयोजने वधन्वानि तन्मसि इति दिग्बन्धः ॐ नमो भगवते रुद्राय नमस्कारं न्यसेत् ॐ मूर्धने नमः नासिकाय नमः ॐ ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः ॐ हृदयाय नमः ह्रें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः ग्राम्नाभ्यै नमः यं पादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनात् भवे भवस्वमां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊरुमध्यमाभ्यां नमः
अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मुखाय नमः ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे हस्तु सदा शिवो मूर्धे नमः अस्य श्री हंस गायत्री महामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्त गायत्री छन्दः हंस गायत्री प्रसाद सिद्ध्यर्थे हंसन्यास जपे विनियोगः हंसाङ्गुष्ठाभ्यां नमः हंसीं तर्जनेभ्यां नमः हंसो मध्यमाभ्यां नमः हंसैं अनामिकाभ्यां नमः हंसौं कनिष्ठिकाभ्यां नमः हंसा करतलकरपृष्ठाभ्यां नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसों शिखायै वषटो हंसैं कवचाय हंसौं नेत्रत्रयाय वंशटो हंसः अस्त्राय फटो भवस्वरो दिग्बन्धः ध्यानं गमागमस्थङ्गजनादिशून्यं चिद्रूपदीपं त्रिपिरापहारम् पश्यामि ते सर्वजनान्तरस्थं नमामि हंसं परमात्मरूपं देहो देवालयः प्रोक्तो जीवो देवः सनातनः तिरेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् हंस हंसेति यो ब्रूयात् हंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेत् इन्द्रादीन् दिक्षु विन्यस्य ॐ भूर्भुवः स्वः ॐ त्रातारविन्द्रमविता रविन्द्रं हवे हवे सुहवपुं शोरविन्द्रं खुवेम शक्रं बृहोदमिन्द्रग् स्वस्ति नो मघवाधात्विन्द्रः ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवः स्वः ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेतो वयासि श्रेष्ठाः यजिष्ठो ब्रह्मितमश्योषुचानो विश्वात्वेषाकुंसि परममुख्यस्मतो ॐ नमो भगवते रुद्राय नं ॐ आग्नेयदिग्भागे अग्नये नमः ॐ भूर्भुवः स्वः ॐ सुगन्धः पन्थामभयं कृणोतु यस्मिन् नक्षत्रे यम एति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रं हविषाय नाम ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे यमाय नमः ॐ भूर्भुवः स्वः ॐ भं असुन्वन्तमैजमानक्षस्तेरस्येत्यान्तस्करस्यान्वेषि अन्यमस्मदिच्छसाद इत्यानमो देवी तुभ्यमस्तु ॐ नमो भगवते रुद्राय भं नैऋत्यदिग्भागे निरतये नमः ॐ भूर्भुवः स्वः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्तेजमानो हविर्भिः अहेणमानो वरुणेः बोद्धिरुषकं समान आयुः प्रमोषीः ॐ नमो भगवते रुद्राय गं पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवः स्वः ॐ वं आनो दीर्घशतनेभिरद्भरकं सहस्रिणेभिर्पयाः यज्ञं वायुमस्मिन् हविषमादयस्व यूयं पात स्वस्तिभिः सदा नः ॐ नमो भगवते रुद्राय वं वायव्यदिग्भागे वायवे नमः ॐ भूर्भुवः स्वः ॐ ते वयं सोमं व्रतेतव मनस्तनोषु बिभ्रतः प्रजावन्तो असीमहि इन्द्राणी देवी सुभगा सुपत्नी ॐ नमो भगवते रुद्राय वायते ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवः स्वः ॐ रुं तमीशानं जगदस्तस्थुषस्पतिं प्रियञ्जिन्वमवसे भूमहे वयं पूषा नो यथा वेदसामसद्वृधे रक्षिता आयुर्दधस्वस्तये ॐ नमो भगवते रुद्राय रुं ईशान्यदिग्भागे ईशानाय नमः ॐ भूर्भुवः स्वः ॐ द्राम् अस्मे रुद्रामेहना पर्वतासो वृत्रहत्ये फलहूतो सतोषाः यशंसतेस्तु पदेठाय पच्चेन्द्रज्येष्ठा अस्माम् अवन्तु देवाः ॐ नमो भगवते रुद्राय द्राम् ऊर्ध्वदिग्भागे आकाशाय नमः ॐ भूर्भुवः स्वः ॐ यं स्योना पृथिवी भवानक्षरा निवेशने
यच्छानः शर्म सप्रथाः ओम नमो भगवते रुद्राय यम ओम अथो दिग्भागे पृथिव्यै नमः ओम ओम भूर्भुवस्सुवः ओम ओम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च शिवतराय च प्रातारमिन्द्रपवितारमिन्द्रं हवे हवे सुहं शूरमिन्द्रं हुवेन शक्रं पुरोहोतमिन्द्रग्रः स्वस्ति नो मघवा धात्विन्द्रः नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च शिवतराय च ओम नमो भगवते रुद्राय ओम ओम पूर्वदिग्भागे ललाटस्थाने रुद्राय नमः ओम भूर्भुवस्सुवः ओम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च शिवतराय च त्वन्नो अग्ने मृणस्य विद्वान् देवस्य हेनो मयासि सीष्ठाः यजश्चोरन्हितमश्रोषु चालो विश्वाद्वेषाकं सप्रममुभ्यस्मतो नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च शिवतराय च ओम नमो भगवते रुद्राय नम ओम आग्नेय दिग्भागे नेत्रयोस्थाने रुद्राय नमः ओम भूर्भुवस्सुवः ओम ओम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च सुगर्णः पन्थामभयं कृणोतु यस्मिन् नक्षत्रे यम एति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तस्य चित्रकं हविषा यजाम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम नमो भगवते रुद्राय ओम दक्षिणदिग्भागे कर्णयोस्थाने रुद्राय नमः ओम भूर्भुवस्सुवः ओम भं नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च शिवतराय च असुन्वन्तमेजमानमिच्छस्तेन स्येत्यान् तस्करस्यान्वेषे अन्यमस्मदिच्छसात इत्याननो देवनिर्देभ्यमस्तु नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम नमो भगवते रुद्राय भं ओम नैऋत्यदिग्भागे मुखस्थाने रुद्राय नमः ओम भूर्भुवस्सुवः ओम गं नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदासास्तेजमानो हविद्भिः अहेमपर्णो वरुणेह भोग्युरुषकुं समान आयुः प्रमोषीः नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम नमो भगवते रुद्राय गं ओम पश्चिमदिग्भागे बाह्वोस्थाने रुद्राय नमः ओम भूर्भुवस्सुवः ओम वं नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवतराय च आनो नियुद्धिशतनेभिरध्वरकं सहस्रनेभिरुपयाहि यज्ञम् वायो अस्मिन् हविषिमादयस्व यूयं पात स्वस्तिभिः सदा नः नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च शिवतराय च ओम नमो भगवते रुद्राय वं ओम वायव्यदिग्भागे नासिकास्थाने रुद्राय नमः ओम भूर्भुवस्सुवः ओम तें शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च वयं सोमं प्रतेतव मनस्तनोषु बिभ्रतः प्रजावन्तो श्रीमहि इंद्राणी देवी सुभगा सुपत्नी नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम नमो भगवते रुद्राय ते ओम उत्तरदिग्भागे जठरस्थाने रुद्राय नमः ओम भूर्भुवस्सुवः ओम रुं नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च शिवतराय च तनीशानं जगतस्तस्थु शस्पतिं धयं जिन्वमवसे होमहे वयं पूषा नो यथा वेदसामसद्वृधे रक्षिता आयुर्दधस्वस्तये नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च शिवतराय च ओम नमो भगवते रुद्राय रुं ओम ईशान्यदिग्भागे नाभिस्थाने रुद्राय नमः ओम भूर्भुवस्सुवः ओम द्रां नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च शिवतराय च अस्मै रुद्रामेहना पर्वतासो वृत्रहत्ये भरहूतो सजोषाः
यशंसते सुमते धायि वज्र इन्द्रज्येष्ठा अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय शिवतराय च ॐ नमो भगवते रुद्राय द्राम् ॐ ऊर्ध्वदिग्भागे मूर्धनिस्थाने रुद्राय नमः ॐ भवः सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना पृथिवी भवाक्षरा निवेशनी यच्छा न शर्म सप्रथाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधो दिग्भागे पादयो स्थाने रुद्राय नमः ॐ भूर्भुवः स्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ अं विभोरसि प्रवाहनो रौद्रेणानीकेन पाहि माग्ने प्रहिमामाहि पुंसि ॐ नमो भगवते रुद्राय अं ॐ शिखास्थाने रुद्राय नमः ॐ भूर्भुवः स्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि माग्ने प्रहिमामाहि पुंसि ॐ नमो भगवते रुद्राय आं ॐ शिरसि स्थाने रुद्राय नमः ॐ भूर्भुवः स्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ इं स्वात्रोऽसि प्रचेता रौद्रेणानीकेन पाहि माग्ने प्रहिमामाहि पुंसि ॐ नमो भगवते रुद्राय इं ॐ मूर्धनिस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ ईं तथोऽसि विश्ववेदा रौद्रेणानीकेन पाहि माग्ने प्रहिमामाहि पुंसि ॐ नमो भगवते रुद्राय ईं ॐ ललाटस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च शिवाय शिवतराय च ॐ उं शिखसि कवि रौद्रेणानीकेन पाहि माग्ने प्रहिमामाहि पुंसि ॐ नमो भगवते रुद्राय ॐ नेत्रयोस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ अङ्घारिरसिबम्भारी रौद्रेणानीकेन पाहि माग्ने प्रहिमामाहि पुंसि ॐ नमो भगवते रुद्राय ॐ कर्णयोस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च शिवाय च शिवतराय च ॐ ऋं अवस्विरसुतवस्वान् रौद्रेणानीकेन पाहि माग्ने प्रहिमामाहि पुंसि ॐ नमो भगवते रुद्राय ॐ मुखस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च शिवाय शिवतराय च ॐ ॐ शुन्धिर्शिवाचार्यो रौद्रेणानीकेन पाहि माग्ने प्रहिमामाहि पुंसि ॐ नमो भगवते रुद्राय ॐ कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ लुं सम्राटशिक्षानो रौद्रेणानीकेन पाहि माग्ने प्रहिमामाहि पुंसि ॐ नमो भगवते रुद्राय लुं ॐ बाह्वस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च शिवाय शिवतराय च ॐ लुं परिषद्योऽसि पवमानो रौद्रेणानीकेन पाहि माग्ने प्रहिमामाहि पुंसि ॐ नमो भगवते रुद्राय ॐ हृदयस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ प्रतक्वासि नभस्वान् रौद्रेणानीकेन पाहि माग्ने प्रहिमामाहि पुंसि ॐ नमो भगवते रुद्राय ॐ नाभिस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ ऐं असंपृष्टोऽसि हव्यसूतो रौद्रेणानीकेन पाहि माग्ने प्रहिमामाहि पुंसि ॐ नमो भगवते रुद्राय
ऐं ॐ कटिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ अर्धमास सुवर्ज्योतिरौद्रेणानीकेन पाहि माग्ने ॐ नमो भगवते रुद्राय ॐ पूर्वस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च शिवतराय च ॐ ब्रह्मज्योतिरसुवर्धमानौद्रेणानीकेन पाहि माग्ने ॐ नमो भगवते रुद्राय ॐ जानुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च शिवतराय च ॐ अजोऽस्यैकद्रौद्रेणानीकेन पाहि माग्ने ॐ नमो भगवते रुद्राय ॐ जङ्घस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ अहिरति बुद्धयोरौद्रेणानीकेन पाहि माग्ने ॐ नमो भगवते रुद्राय ॐ पादयोस्थाने रुद्राय नमः అవవాన్ని చూస్తూ చెప్పుకో తవక్ అస్థిగతైః సర్వపాపైః ప్రముచ్యతే సర్వభూతేషు అపరాజితః భవతి తతః భూతప్రేత పిశాచ బద్ధ బ్రహ్మరాక్షస యక్ష యమదూత శాకినీ ఢాకినీ హాకినీ శత్రు సర్పద సర్ప శ్వాపద తస్కర జ్వరాది ఉపద్రవజః ఉపఘాతాః సర్వే జ్వలంతం పశ్యంతు మాం రక్షन्तు మమ సహ కుటుంబం రక్షन्तు నమః శివాయ ఆత్మరక్షా ఓం మనోజ్యోతిర్జుషతామాజ్యం విచ్ఛిన్నం యజ్ఞకం సమిమం దధాతు బృహస్పతిస్తమితామిమన్నా విశ్వే దేవా ఇహమాదయంతాం గుహ్యాయ నమః అబోధ్యజ్ఞः సమిధా జనానాం ప్రతిధేను వివాయతే ఉషాసం యహ్వా ఇవ ప్రభయాముజ్జహానాః ప్రభా నవస్య స్రతేనాకమచ్చ నాభ్యై నమః అగ్నిర్మూర్ధా దివః కృతపదః పృథివ్యా అయం అపాగం రేతాగం సృజంతి హృదయాయ నమః మూర్ధానం దివో అర్ధం పృథివ్యా వైశ్వానరమృతాయ జాతమగ్నిం కవికం సమ్రాజమదజంజలానామాసన్నాపాత్రం జనయంత దేవాః కంఠాయ నమః మర్మాణి దేవర్మభిశ్చాదయామి సోమస్త్వా రాజామృతేనాభివస్తాన్ గురోర్వరీయో వరివస్తేస్తు జయంతంత్వామనుమదంతు దేవాః ముఖాయ నమః జాతవేదా ఇది వా పావకోసి ఈశ్వరో ఇది వా వైద్యుతోసి సంప్రజాభ్యో యజమానాయ లోకం ఊర్ధ్వం పుష్టిం దదభ్యావృత్స్వ శిరసే నమః బ్రహ్మాత్మన్ వదసృజత తదకామయత సమాత్మనా పద్యేయేతి ఆత్మన్నాత్మన్నిత్యామంత్రయత తస్మై దశమకం హోతః ప్రత్యశృణోత్ స దశహోతో భవతు దశహోతో హవైనామైషః తం వా ఏతం దశహోతకం సంతం దశహోతేత్యాచక్షతే పరోక్షేణ పరోక్షప్రియా ఇవ హి దేవాః ఆత్మన్నాత్మన్నిత్యామంత్రయత తస్మై సప్తమకం హోతః ప్రత్యశృణోత్ స సప్తహోతో భవతు సప్తహోతో హవైనామైషః తం వా ఏతకం సప్తహోతకం సంతం సప్తహోతేత్యాచక్షతే పరోక్షేణ పరోక్షప్రియా ఇవ హి దేవాః ఆత్మన్నాత్మన్నిత్యామంత్రయత తస్మై షష్ఠకం హోతః ప్రత్యశృణోత్ షడ్ఢోతో భవతు షడ్ఢోతో హవైనామైషః తం వా ఏతకం షడ్ఢోతకం సంతం షడ్ఢోతేత్యాచక్షతే పరోక్షేణ పరోక్షప్రియా ఇవ హి దేవాః ఆత్మన్నాత్మన్నిత్యామంత్రయత తస్మై పంచమకం హోతః ప్రత్యశృణోత్ స పంచహోతో భవతు పంచహోతో హవైనామైషః తం వా ఏతం పంచహోతకం సంతం పంచహోతేత్యాచక్షతే పరోక్షేణ పరోక్షప్రియా ఇవ హి దేవాః ఆత్మన్నాత్మన్నిత్యామంత్రయత తస్మై చతుర్థకం హోతః ప్రత్యశృణోత్ స చతుర్హోతో భవతు చతుర్హోతో హవైనామైషః తం వా ఏతం చతుర్హోతకం సంతం చతుర్హోతేత్యాచక్షతే పరోక్షేణ పరోక్షప్రియా ఇవ హి దేవాః
त्वं वै मेने तिष्ठकं होतः प्रत्यश्रौषीः त्वयैनानाख्यातार इति तस्मान्नुहैनागुश्चतुर्होतार इत्याचक्षते तस्माच्छुश्रोषः पुत्राणागुं हृद्यतमः नेतिष्ठो ब्रह्मणो भवति य एवं वेद इत्यात्मरक्षा कर्तव्या येनेदं भूतं भुवनं भविष्यत् परिगृहीतमृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरायतो वाचा मनसा चारयन्ति यत्संविदं मनः सञ्चरन्ति प्राणिनस्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे शृण्वन्ति विदधे सुधीराः यदपूर्वं यक्षन्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो धृतिश्च यज्ज्योतिरन्तर्वृतं प्रजासु यस्मान्नऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु तुषारधिरश्वानमयुः मनुष्यान् मे नीते पशुभिर्वाणीवान् हृत्प्रविष्टं यदचरं यविष्टं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामययोगं यस्मिन् प्रतिष्ठा भाविभाराः यस्मिद्दुश्चित्तकं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्र षष्ठं त्रिशतकं सुवीर्यं यज्ञस्य गुह्यन्नवनावमाह्यं दशपञ्चत्रिपुंशतं यत्परं तन्मे मनः शिवसङ्कल्पमस्तु यज्जागृतो दूरमुदेति सर्वं तत्सुप्तस्य तथैवेति दूरङ्गमं ज्योतिषां ज्योतिर्गं तन्मे मनः शिवसङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तु चन्द्रमास्तन्मे मनः शिवसङ्कल्पमस्तु ये नद्यो पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च तेनेदं जगद्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदयं ये च देवा ये दिव्या आपो ये सुवस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यतो सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एकादशशतं च सहस्रं चायुतं च लीतं च प्रीतं च अर्बुदं च न्यर्बुदं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्चपञ्चादशशतं सहस्रमयितं न्यर्बुदं च ते अग्निचित्तेष्टकास्तागुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्यैतं धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतमिन्दुं स्थावरं जङ्गमन्द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव तत्परात् चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं ब्रह्म तत्परात् परतो हरिः यत्परात् परतो धीशं तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी अर्घ्यसामाधर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रेरः प्रणवश्रुतिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रेतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणमात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्दुष्टन्धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ति तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासा हिमवद्गिरिकन्यया नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो उत विश्वतस्पाक् सम्बाहुभ्यां नमति सम्पदत्रैर्द्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु वेदानधीत सर्वशास्त्रमयं विदुः इतिहासपुराणानां तन्मे मनः शिवसङ्कल्पमस्तु मानो महापुतमानो अध्वकं मानौक्षन्तपुतमानौक्षितम् मानवधे पितरं मोदमातरं प्रियामानस्तनवो रुद्ररीरिषस्तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोके तनये मान आयुष्मानो गोषुमानो वीरान्मानो रुद्रभामितो मधेर्हविष्मन्तो नमसा विधेमते तन्मे मनः शिवसङ्कल्पमस्तु अर्धकं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु तद्रुद्राय प्रतेजसे मेघस्तमाय तव्यसे
वचसे ओचे मशत्तमं हृदे सर्वोह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु मनश्शिवसङ्कल्पमस्तु ब्रह्मज्ञानं प्रथमं पुरस्तात् सीमतस्सृजो वेन आवः सबुद्धिनया उपमास्य विष्ठाः सतश्चयो निमसतश्च विवस्तन्मे मनश्शिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वे गैत्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः तस्मै देवाय हविषा विधेम तन्मे मनश्शिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशंयस्य देवाः यस्य छायामृतं यस्य मृत्यः तस्मै देवाय हविषा विधेम मनश्शिवसङ्कल्पमस्तु गन्धद्वारान्तराधरुषा नित्यपुष्टाङ्गरीषिणी ईश्वरीकं सर्वभूतानान्तामिहोपह्वये श्रियं तन्मे मनश्शिवसङ्कल्पमस्तु यो रुद्रो अग्नो यो अप्सुय ओषधीशयो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनश्शिवसङ्कल्पमस्तु चैव पुरुषस्तु उक्तं च नित्यशः महादेवेन तत्तुल्यं तन्मे मनश्शिवसङ्कल्पमस्तु यैदं शिवसङ्कल्पं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनश्शिवसङ्कल्पमस्तु ओं नमो भगवते रुद्राय शिवसङ्कल्पकं हृदयाय नमः ओं सहस्रशीर्षः पुरुषः सहस्राक्ष सहस्रपात् सभौमं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यं कृतामृतत्वस्य शानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ध्यायातुश्च पुरुषः अदोऽस्य विश्वाभूतानि कृपादस्यामृतं दिवि कृपादोऽर्ध उदयत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यक्रामतु शासनान शने अभि तस्मात् विराट जायत विराजोऽधिपुरुषः स जातोऽत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्मैर्धमः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वानाः अपद्धन् पुरुषं पशुं तयज्ञं बर्हिषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा यजन्त साध्यया ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं पृषदाज्यं पशोगस्तागश्चक्रे वाह्यव्यानो ग्राम्यश्च ये तस्माद् यज्ञात् सर्वहुतः सामान्ययज्ञे छन्दागुंसयज्ञे तस्मादश्वा जायन्त एकेशोभयादतः गावो हयज्ञे तस्मात् जाता अजावयः यत्पुरुषं यदधुः तथाव्यकल्पयन् मुखङ्गमस्य कौ बाहु काभूरूपादावुच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः पूर्वतस्य यद्वैश्यः पद्भ्यां श्रोत्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनु यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वानमृतयः भवति नान्यः पन्था अयनाय विद्यते देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ नमो भगवते रुद्राय पुरुषसूक्तकं शिरसे स्वाहा अभ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा दधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतयः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रवन् यस्मैवं ब्राह्मणो विद्यात् तस्य देवा सदवशे
ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण ॐ नमो भगवते रुद्राय उत्तरनारायणशिखायै वषटु ॐ आशिशिशानो वृषभो युद्धमो घनाघनः शोभनश्च वृषणीनाम् सङ्क्रन्दनो निमिष एकवीरः शतकं सेना अजयत्साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुष्यमनेन धृष्णुना तदिन्द्रेण तत्सहध्वंयुधो नरशिशुहस्तेन कृष्णा सैषुहस्तैः सनिशङ्गिभिर्वशी सर्गुस्रष्टा सयुध इन्द्रो गणेन सकं सृष्टरित्समपाबाहुशर्धियोर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्यपिता रथानाम् गोत्रभिदम् गोविदम् वज्रबाहुञ्जयन्तमज्म प्रवृणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायोऽनुसगुं रभध्वम् बलविज्ञाय स्थविरः प्रवीरः सहस्वानुवाजी सहमानमुग्रः अभिवीरोऽभिसस्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवितो अभिगोत्राणि सहसा गाहवानो दायो वीरश्चतमन्योरिन्द्रः दुष्यवनः पृतनाषाढयुध्योऽस्माकं सेना अवतु प्रयुत्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनाम् जयन्तीनाम् मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतागुं शर्षभुग्रम् महामनसाम् भुवनच्यवानाम् घोषो देवानाम् जयतामुदस्थादु अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकय्याशवस्ताजयन्तु अस्माकम् वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्धरुषयमघवन्नायुधान्युत्सत्त्वनाम् मामकानाम् महागुंसि वाजिनाम् वाजिनान्युद्रधानाम् जयतामेतु घोषः उपप्रेत जयता नरस्थिरावः सन्तु बहवः इन्द्रो वश्यर्म यच्छत्वना धृष्या यथा सथा अवसृष्टा परापतशरव्ये ब्रह्मसगुंष्यता गच्छामित्रान् प्रविशमैषान् कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ता पुरोर्वरीयो वरिवस्ते अस्तु जयन्तम् त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु असुरानजयन्तदप्रतिरथस्य प्रतिरथत्वं यदप्रतिरथम् द्वितीयोः तान्वाः प्रत्येव तेन यजमानो भ्रातृव्याञ्जयत्यथो नभितमेवाभिजयति दशाक्षरा विराट् विराजेमो लोको विधृता लोकयोर्विधृत्या अथो दशाक्षरा विराडन्नं विराट् विराज्येवान्नाद्ये प्रतिष्ठत्य सदिवा अन्तरिक्षमन्तरिक्षमिवाग्निद्रमाग्निद्रेष्मानन्निदधाति ॐ नमो भगवते रुद्राय आशुष्युषानो अप्रतिरथं कवचाय हुम् ॐ प्रतिपूरुषमेककपालान् निर्वपत्येकमतिरिक्तं यावन्तो गृह्यास्मस्तेभ्यः कमकरं पशूनागुं शर्मासि शर्म यजमानस्य शर्म मे यच्छेक एव रुद्रो न द्वितीयायतस्थास्ते रुद्रपशुस्तञ्जुषस्वैषते रुद्रभागः सहस्रस्राम्बिकया भेषजङ्गवेश्वाय पुरुषाय भेषजमथो अस्मभ्यं सुभेषजं यथा सति सुगं मेषाय मेष्या अवामरुद्रपति मह्यमदेवं त्र्यम्बकम् यथा न श्रेयसः करद्यथा नो वस्य सः करद्यथा पशुमतः करद्यथा नो विवसाययात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकविवबन्धनान् मृत्योर्मुक्षीयमामृतात् एष ते रुद्रभागस्तन्दिशस्वतेनावसेन परो मूजमतोऽप्यवतदधन्वापि नागहस्तः कृत्तिवासाः प्रतिपूरुषमेककपालान् निर्वपति जाता एव प्रजा रुद्रान् निरवदयते एकमतिरिक्तम् जनिष्यमाना एव प्रजा रुद्रान् निरवदयते एककपाला भवन्ति एकदैव रुद्रन् निरवदयते नाभिकारयति यदभिकारयेत्
अन्तर्वचारिणगं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्धि रुद्रस्य भागधेयम् इमान् दिशयन्ति एषा वै रुद्रस्य ऋको स्वायामेव दिशि रुद्रं निरवधयते रुद्रो वा अपशुकाया आहुत्यैनातिष्ठत असौते पशुरिति निर्दिशेद्यन्विष्यात् यमेव द्वेष्टि तमस्मै पशुन्निर्दिशति यदि न द्विष्यात् आखुस्ते पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यान् चतुष्पथे जुहोति एष वा अग्नीनाम् पड्वीशो नाम अग्निवत्येव जुहोति मध्यमेन पर्णेन जुहोति सृभ्येषा अथो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निरवधयते एष ते रुद्रभागः सहस्रस्राम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसा तया वा एष हिनस्ति यगुं हिनस्ति तयैवैनगुं सह शमयति भेषजङ्गवैत्याः यावन्त एव ग्राम्याः पशवः तेभ्यो भेषजं करोति अवाम्बरुद्रमतिमहेत्याः आशिषमेवैतामाशास्ते त्र्यम्बकं यजामः इत्याह मृत्योर्मुक्षीयमामृतादिति वा वै तदाह उत्किरन्ति भगस्य लीप्सन्ते मूते कृत्वा सजन्ति यथा जनय्यते असङ्करोति तादृगेव तदु एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तर्हित्यै प्रवाहेतेऽस्मान् लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यञ्चरं पुनरेत्य निर्वपति इयं वा अदितिः अस्यामेव प्रतितिष्ठन्ति बिभ्राट् बृहत्पिबत सौम्यं मध्वायर्दधद्यज्ञपतापविष्कृतम् वातजूतो यो अभिरक्षति त्मना प्रजाः पुपोष पुरुधा विराजति ॐ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषलो ॐ त्वमग्ने रुद्रोऽसुरो महादिवस्त्वगुं शब्दो मारुतं वृक्ष ईशिषे त्वं वातैरुणैर्यासिषङ्गयस्त्वं पूषा विधतः पासिनुत्मना आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययजगोरोदस्योः अग्निं पुरातनयत्नो रचित्ताद्धिरण्यरूपमोसे कृणुध्वम् अग्निर्होता निशसादाय जीयानुपस्थे मातस्सुरभावलोके युवा कविः पुरुनिष्ठः धर्ता कृष्टीनामुतमध्ययुद्धः साध्वैमकर्देववीतिन्नो अद्य यज्ञस्य जिह्वा विदामगुह्यात् स आयुरागात् सरभिर्वसानो भद्रामकर्देवहूतिन्नो अद्य अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्विरुधः समञ्जन् सद्यो जज्ञानो विहीनिद्धोऽख्यदा रोदसी भानुना भात्यन्तः त्वेवसूनि पुर्वलेकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सर्वं सौभगानि पावके तुभ्यन्त अङ्गिरस्तमविश्वाः सुक्षितयः पृथको अग्ने कामाय ये मिरे अस्यामतं काममग्ने तपोत्यस्यामरयिं रयिवः सुवीरम् अस्यामवाजमभिवाजयन्तोऽस्यामद्युम्नमजराजरन्ते श्रेष्ठय्यविष्टभारताग्ने द्युमन्तमाभरा रघुर्मयीं सश्वितानस्तन्यतो रोचनस्थाधरेभिर्नारदद्भिर्यविष्ठः यः पावकः पुरुतमः पुरोणि पृथोऽन्यज्ञरनियाति भर्वन्नो आयुष्टे विश्वतो दधदयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुर्दा अग्ने अभिषोजुषाणो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षतादिमम् तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने ददामि सुष्ठुतिम् दिवस्परिप्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सु नृमणाजस्रविन्धानयेनं जरते स्वाधीः शुचिः पावकवन्द्योऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः वृषाणो रुक्मपुर्याव्यद्यो दुर्मनुषमाश्रियेण चानः
अग्निरमृतो भवद्वयोभिर्यते नन्द्योर्जयश्वेताः आयदिशे नृपदन्ते नक्षिरेतो निषिक्तं द्योरभीके अग्निश्रद्धमनवद्यैव नग्गुस्वाधयञ्जनयत् सौदयच्च सतेजीयसा मनसात्वोत उत शिक्षस्व पत्यस्य शिक्षोः अग्नेरायो नृतमस्य प्रभूतौ भूयामते सुश्रुतयश्च वस्वः अग्ने सहन्तमाभरद्युम्नस्य प्रासहारयम् विश्वायश्च ऋषणेरभ्यावाजेषु सासहतो तमग्ने पृतला सह गौरैवं सहस्व आभर त्वं हि सत्योऽद्भुतो दाता वाचस्य गोमतः उक्षान्नाय वशान्नाय सोमपृष्ठाय वेधसे सोमैर्विधे माग्नये पद्माहि सूनोऽस्यद्मसद्वा चक्रे अग्निर्जनुषाज्मान्नम् सत्वन्न ऊर्जसन ऊर्जन् धाराजेवजेवृकेक्षेष्यतः अग्न आयोगुं शिपवस आसुपोर्जमिषञ्जनः आरे पाठस्व दुच्छुला अग्ने पवस्व स्वपास्मे वर्चस्व वीर्यम् तथत्पोषकुं रयिं मयि अग्ने पावकरोचिषा मन्त्रया देवजिह्वया आदेवान्वक्षीक्षि च सनः पावकदी दिवोऽग्ने देवागुम् इहाव उपयज्ञकुं हविश्चनः अग्निश्रुतिर्वदतमः श्रुतिर्विप्रश्रुतिः कविः श्रुतिरोचताहुतः उदग्ने श्रुतयस्तव शुक्राभ्राजन्त ईरते तपज्योतिकुश्चयः त्वमग्ने रुद्रोऽसुरो महो दिवः त्वं शर्धो मारुतं वृक्ष ईशिषे त्वं वातैरुणैर्याशिषङ्गयः त्वं पूषा विधतः पासिनुत्मला देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीयाश्चतुर्थेषु श्रयध्वं चतुर्थाः पञ्चमेषु श्रयध्वं पंचमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशास्त्रयोदशेषु श्रयध्वं त्रयोदशाश्चतुर्दशेषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं पंचदशा षोडशेषु श्रयध्वं षोडशा सप्तदशेषु श्रयध्वं सप्तदशा अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविपुंसेषु श्रयध्वं एकान्नविपुंसा विपुंसेषु श्रयध्वं विपुंसा एकविपुंसेषु श्रयध्वं एकविपुंसा द्वाविपुंसेषु श्रयध्वं द्वाविपुंसास्त्रयोविपुंसेषु श्रयध्वं त्रयोविपुंसाश्चतुर्विपुंसेषु श्रयध्वं चतुर्विपुंसा पञ्चविपुंसेषु श्रयध्वं पञ्चविपुंसा षड्विपुंसेषु श्रयध्वं षड्विपुंसा सप्तविपुंसेषु श्रयध्वं सप्तविपुंसा अष्टाविपुंसेषु श्रयध्वं अष्टाविपुंसा एकान्नत्रिपुंसेषु श्रयध्वं एकान्नत्रिपुंसास्त्रिपुंसेषु श्रयध्वं त्रिपुंसा एकत्रिपुंसेषु श्रयध्वं एकत्रिपुंसा द्वात्रिपुंसेषु श्रयध्वं द्वात्रिपुंसास्त्रयस्त्रिपुंसेषु श्रयध्वं देवास्त्रिरेकादशास्त्रिस्त्रयस्त्रिपुंसाः उत्तरे भवत उत्तरवत्त्रान उत्तरसत्त्वानः यत्कामयं जुहोमि तन्मे समृद्धिया वैर्गुस्यामपतयोरयीणाम् भूर्भुवस्व स्वाहा ओम नमो भगवते रुद्राय त्वमग्ने त्वमग्ने शतद्रियमिति अस्त्राय पडु भूर्भुवस्वमरोमति दिग्बन्धः ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे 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 भवस्वमां भवत्तमाय ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमथनाय नमः सर्वभूतदमनाय नमो नमः घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो अष्टाङ्गं प्रणम्य ओम हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीर्यामुते मां कस्मै देवाय हविषा विधेम पुरसा नमः
ओम यः पान्हतो निमिषतो महित्वैद्राजा जगतो बभूव य ईशे यस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम शिरसा नमः। ओम ब्रह्मजिज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह स बुद्धनिया उपमा अस्य विष्ठा सतश्च योनि मसतश्च विवह दृष्ट्या नमः। ओम महीद्योः पृथिवी च नयमै यज्ञं मिमिक्षतां विवृतान्नो भरीमभिः मनसा नमः। ओम उपश्वासय पृथिवी मुतद्यां पुरुत्राते मनुतां विष्ठितं जगतु सतुन्दुभे सजोरिन्द्रेण देवैर्दूराद्दवीयोपसेध शत्रून् वचसा नमः। ओम अग्नेनय सुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् योध्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नमोक्तिं विधेम पद्भ्यां नमः। ओम याते अग्ने रुद्रया तनोस्तया नः पाहि तस्या आस्ते स्वाहा याते अग्ने याशया रजाशया हराशया तनोर्वरिशिष्ठा गह्वरेष्ठोऽग्रं वचो अपावधीन् त्वेषं वचो अपावधि गुस्वाहा कराभ्यां नमः। ओम यमयमप्रस्तरमाहि सीतान्यरोभिः पितृभिः संविधानः अथात्मानगुं शिवात्मानगुं श्री रुद्ररूपिणम् एवं ध्यायेत् शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रं दशभुजगं सर्वाभरणभूषितं नीलग्रीवं शशाङ्कचिह्नं नागयज्ञोपवीतिनं नागाभरणभूषितं व्याघ्रचर्माम्बरधरं कमंडल वक्षसूत्रधरमभयवरकरं शूलहस्तं ज्वलन्तं कपिलजटाजूटिनं शिखामुद्योतधारिणं वृषस्कन्दसमारूढमुमादेहाधारिणम् अमृतेनाप्लुतं हृष्टं दिव्यभोगसमन्वितं दिग्देवता समायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणं एवगं रूपिणमेवं ध्यात्वा विदिः सम्यक् ततो यजनमारभेतु। अधातो रुद्रस्नानार्चनाभिषेकविधिं या आख्यास्यामः उदिदेवतीर्थे स्नात्मोदेति शुचिः प्रेतो ब्रह्मचारी शुक्लवासः तस्य दक्षिणा प्रत्यग्देशे तन्मुखं स्थित्वा आत्मनि देवता स्थापयेत्। ओम प्रजनने ब्रह्मा तिष्ठतु पादयोर्विष्णुस्तिष्ठतु हस्तयोर्हरस्तिष्ठतु बाह्वोरिन्द्रस्तिष्ठतु जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतु कंठे वसवस्तिष्ठन्तु वक्त्रे सरस्वती तिष्ठतु नासिकयोर्वायुस्तिष्ठतु नयनयोश्चन्द्रादित्यौ तिष्ठेतां कर्णयोरश्विनौ तिष्ठेतां ललाटे रुद्रास्तिष्ठन्तु मूर्धन्यादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतः शूली तिष्ठतु पार्श्वयोः शिवा शंकरौ तिष्ठेतां सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वतो ज्वालामाला परिवृतास्तिष्ठन्तु सर्वेष्वङ्गेषु सर्वा देवताः यथास्थानं तिष्ठन्तु मां रक्षन्तु। यजमानगो रक्षन्तु। ओम अग्निर्मे